अयोध्यायां भगवतः श्रीरामस्य बालस्वरूपस्य प्राणप्रतिष्ठा समारोहमालक्ष्य सज्जताः सजवं प्रवर्तन्ते। काशीनगरस्य डोमराजानं समेत्य 15 जनाः प्राणप्रतिष्ठानुष्ठानस्य भविष्यन्ति यजमानाः। श्वः आयोजयिष्यमानस्य भव्यसमारोहस्य साक्षिणः भवितुं विदेशेभ्यः श्रद्धालवः आगच्छन्ति। प्रधानमंत्री नरेंद्र मोदी धनुष्कोडी स्थिते कोठंडा रामस्वामी मंदिरे करिष्यति पूजार्चनम्। धनुष्कोडीं निकषा अरिचल मुनाई इत्यत्र अपि यास्यति प्रधानमंत्री, यत्र रामसेतोः निर्माणमपि अभवत्। केंद्रीय गृहमंत्री अमित शाहः अद्य छत्तीसगढ़ यात्रायै यास्यति। रायपुरे अनेकेषु कार्यक्रमेषु सम्मिलितः भविष्यति अमित शाहः। इस्राएल देशे पुनरारब्धं प्रधानमन्त्रिणः नेतन्याहु इत्यस्य विरुद्धं विरोधप्रदर्शनम्। तैल अवीव इत्यत्र सहस्रशः प्रदर्शनकारिणः एकत्रिताः अभवन्। सत्तापरिवर्तनस्य याचनामालक्ष्य प्रशासनविरुद्धं प्रदर्शनम्। सात्विक साईराजः रंकीरेड्डी चिराग शेट्टी इत्यनयोः युगलम् इंडिया ओपन प्रतियोगितायाः अन्तिमचक्रे प्रविष्टवत्। प्रागुपान्त्यचक्रे मलेशिया दलस्य युगलं पराजितं। तत्रैव पुरुषैकलस्पर्धायाः प्रागुपान्त्यचक्रे एसएच प्रणोयः पराजितः। अन्ताराष्ट्रीय क्रिकेट परिषदः 19 आयुवर्गस्तरीये विश्वचषके भारतीय दलस्य विजयेन सह समारम्भः। प्रथमे द्वन्द्वे बांग्लादेश दलं 84 धावनाङ्कैः पराभूतम्। अभिवादये, अहमस्मि नीतेश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। अयोध्यानगर्यां भगवतः श्रीरामस्य बालस्वरूपस्य रामलला इत्येतस्य प्राणप्रतिष्ठा समारोहम् ऐतिहासिकं निर्मातुं सज्जताः अन्तिमचरणे विधीयमानाः सन्ति। काशीनगर्याः डोमराजा सहिताः 15 जनाः प्राणप्रतिष्ठानुष्ठानस्य यजमानत्वेन उपस्थास्यन्ति। अत्रान्तरे सोमवासरे आयोक्ष्यमाणस्य भव्यसमारोहस्य साक्षित्वेन भवितुं देशविदेशेभ्यः श्रद्धालवः अयोध्यां समायान्ति। प्रधानमंत्री नरेंद्र मोदी अद्य तमिलनाडु राज्ये धनुष्कोडी स्थलस्य कोठंडाराम स्वामी मंदिरे पूजाम् अनुष्ठीयात्। धनुष्कोडीति नामके स्थाने स्थितम् एतत् मन्दिरं श्रीमते कोठंडाराम स्वामिने समर्पितमस्ति। कोठंडाराम नाम्नः अर्थः धनुषधारी रामः इति अस्ति। मान्यतानुसारम् अत्रैव स्थाने विभीषणः प्रथमं तावत् श्रीरामं सम्मिल्य तदीयं शरणम् अभियाचितवान् आसीत्। ध्येयं यत् कोठंडाराम स्वामी मंदिरे दर्शनपूजनानन्तरं धनुष्कोडीं निकषा स्थितम् अरिचल मुनाई स्थलम् अपि गच्छेत्। मान्यते यत् इतः एव रामसेतोः निर्माणकार्यम् आरब्धमासीत्। तत्रैव प्रधानमंत्री नरेंद्र मोदी तमिलनाडु राज्यस्य यात्रायामस्ति। असौ रामेश्वरम् इत्यत्र मार्गीय प्रदर्शनं कृतवान्। प्रधानमन्त्रिणः मोदिनः अभिवादनाय वीथिषु विशालः जनसमूहः समागतः दृष्टिङ्गतः। मोदिनः मार्गप्रदर्शनक्रमे अनारतं पुष्पवृष्टिं कृत्वा जनाः तदीयं भव्यं स्वागतं कृतवन्तः। प्रधानमन्त्रिणा च हस्तोत्थापनपूर्वकं जनैः विधीयमानम् अभिवादनं प्रति स्वकीयः आभारभावः अपि प्रकाशितः। प्रधानमंत्री नरेंद्र मोदी तिरुचिरापल्ली स्थिते श्रीरंगनाथस्वामिन मंदिरे ह्यः प्रार्थनां कृतवान्, अथ गरुडमूर्तेः अपि दर्शनम् अनुष्ठितवान्। प्रधानमंत्री मंदिरे गजराजादाशीर्वादम् अपि गृहीतवान्। तिरुचिरापल्ली नगरस्य श्रीरंगम क्षेत्रे स्थितः एषः मन्दिरः देशस्य प्राचीनतमेषु मन्दिरपरिसरेषु अन्यतमः अस्ति। पुराणानि संगमयुगीन ग्रन्थान् च समेत्य विभिन्नेषु प्राचीनग्रन्थेषु अस्य मन्दिरस्य उल्लेखः प्राप्यते। एतद् मन्दिरं स्ववास्तुवैभवस्य असंख्यप्रतिष्ठितगोपुराणां प्रसिद्धमस्ति। एतस्मिन् हि मन्दिरे पूजितः मुख्यः देवः श्रीरङ्गनाथस्वामी अस्ति, यः भगवतः विष्णोः सुप्तरूपः अस्ति।
वैष्णवधर्मग्रन्थेषु तावत् एतस्मिन् मन्दिरे पूजितायाः प्रतिमायाः अथ च अयोध्यायाः मिथः सम्बन्धः उक्तः अस्ति। एवं स्वीक्रियते यत् श्रीरामः तस्य पूर्वजाः च पूजिताः विष्णोः या मूर्तिं पूजयन्ति स्म सा एव मूर्तिः विभीषणाय लङ्कादेशं प्रति नेतुम् उक्ता आसीदिति। तावत् मार्गे सा एव मूर्तिः श्रीरङ्गे स्थापिता इत्यपि विश्वासः। रामायणम् अस्मदीयं राष्ट्रियमहाकाव्यम् इति सर्वविदितमेव। अथ च भवद्भिः एतदपि द्रष्टुं शक्यते यद् रामायणस्य संस्काराणि अनेकानि भिन्नभिन्नभाषासु रचितानि आप्यन्ते इति। ह्यः प्रधानमन्त्री नरेन्द्र मोदी श्रीरङ्गमन्दिरे तमिळ्भाषिकस्य कम्बरामायणस्य पाठं श्रुतवान्। एतद् नूनमेव अतीव विशिष्टं यतः 12 शताब्द्यां प्रख्यातेन तमिळ्कविना कम्बन् इत्येतेन रचितं रामायणं रामायणीय प्राचीनतमेषु संस्करणेषु अन्यतममस्ति। यः प्रधानमन्त्री यद् मन्दिरं गतवान् तस्य कम्बरामायणेन सह गहनः सम्बन्धः अस्ति, यतः एतस्मिन्नेव मन्दिरे तमिळ्कविः कम्बन् इत्यसौ प्रथमवारं स्वकीयरामायणस्य सार्वजनिकप्रस्तुतिं कृतवान्, यस्याः जनाः बहुवा आदरं विहितवन्तः। अद्यत्वे अपि तस्य अवसरस्य स्मरणार्थं मन्दिरे कम्बरामायणमण्डपः इत्याख्यः मञ्चः अस्ति। प्रधानमन्त्री मोदी तस्मिन्नेव स्थाने उपविष्टवान् यत्र कम्बः प्रथमवारं तमिळ्रामायणं गीतवान्। एतेन अवश्यं तेन तमिळनाडु श्रीरामाणां गहनं बन्धनम् इतोपि सुदृढं कृतम्। अयोध्यायां प्राणप्रतिष्ठा कार्यक्रमे सहभागितां कर्तुम् आगतेभ्यः आगम्यमानेभ्यः च प्रायः 400 साधुभ्यः आवासादिव्यवस्था तत्र कृता अस्ति। तेषां निवासाय तीर्थक्षेत्रपुरं नाम्ना षण्नगरयुता उपनगरी निर्मिता अस्ति। एतेषां नगराणां नामानि महापुरुषाधृतानि सन्ति, यथा मेरोपन्तपिङ्गले नगरं, महन्तश्री अवैद्यनाथनगरं, स्वामी वामदेवमहाराजनगरम् इति। तत्र व्यवस्थायां दायित्वं निभालयन् विश्वहिन्दुपरिषदः क्षेत्रसङ्घटनमन्त्री सोहन सोलंकी नगरविवरणं संसूचितवान्। यहाँ पर अयोध्या जी में तीर्थ क्षेत्रपुरम लगभग 45 एकड़ ज़मीन पर बसाया गया है। टीन की सीटी बसाई गई है, जिसमें 4000 पूज्य संतों के आवास की व्यवस्था की गई है। हम सब ने पूरी तैयारी कर ली है। करीब 1200 कक्ष पूज्य संतों के आवास के लिए जो आवश्यक व्यवस्थाओं की ज़रूरत पड़ती है, वो सारी व्यवस्थाओं से परिपूर्ण हमने 1200 कक्ष तैयार कर लिए हैं। इस पूरे परिसर में लगभग 500 कार्यकर्ता हमारे हैं जो पिछले 1-1.5 महीने से इस पूरे परिसर की तैयारी में लगे हैं। वे सब पूज्य संतों के आगमन के स्वागत के लिए और उनकी सब प्रकार की सेवा करने के लिए आतुर हैं, तत्पर हैं। इस पूरे नगर में हमने 6 नगर बसाए हैं, 6 नगर बनाए हैं। 6 नगरों में अलग अलग देश के अलग अलग राज्यों के आवास की व्यवस्था की है। तत्रैव देशस्य विविधेभ्यः भागेभ्यः कार्यकर्तारः सेवारताः सन्ति। कूचबिहारतः आगतः कार्यकर्ता रामकृष्णमुंशी अपि अत्रावसरे स्वीयां प्रसन्नतां प्रकटितवान्। 92 में मैं करसोबा कर चुका हूँ, इसलिए इच्छा भी था इधर में आने के लिए मंदिर निर्माण के समय। तो इधर में आके जब हम लोगों को ये सूचना मिला कि साधु संत यहाँ पे आएंगे, 5000 साधु संत यहाँ पर रहेंगे, सारा देश से विदेश से यहाँ पर आएंगे, तो ये बड़ा बड़ा साधु संत आएंगे, बड़ा बड़ा कार्यकर्ता आएंगे, तो ये सब उनका सेवा करने का हमको जो मौका मिला है, यही प्रभु राम की इच्छा है। अयोध्यानगर्यां श्रद्धालूनां कृते अतिथीनां च कृते विविधव्यवस्थाः कृताः सन्ति। तासु चिकित्साव्यवस्था अपि अन्यतमा। तत्र देशस्य विभिन्नभागेभ्यः चिकित्सकाः आगत्य सेवां कुर्वन्तः सन्ति। अयोध्यास्थिते कारसेवकपुरम् इत्याख्ये विश्वहिन्दुपरिषदः कार्यालये श्री सत्यसाई चिकित्सालयात् चिकित्सकाः आगत्य शिविरे रामभक्तानां सेवां कुर्वन्ति। चिकित्सकाः अपि उत्साहिताः सन्ति, अथ विशेषरूपेण श्रीरामभक्तानां सेवां कृत्वा प्रसन्नमनसः दृश्यन्ते। हमारी ये संस्था लगभग पूरे मंथ 15 जनवरी से लेकर 15 फरवरी तक इस सेवा का अवसर देता रहेगा
और मंदिर परिसर में आने वाले सभी दर्शनार्थी इस सेवा का लाभ ले सकेंगे और हम इस सेवा में सम्मिलित होकर बहुत गर्वान्वित महसूस कर रहे हैं। सर्वेपि जानन्ति यत् भगवतः श्रीरामस्य बालविग्रहस्य प्राणप्रतिष्ठा श्वः अर्थात् सोमवासरे अयोध्याधाम्नि भविष्यति। ततः पूर्वं भगवतः श्रीरामस्य बालस्वरूपस्य सौन्दर्यं वर्णितवन्तः जगद्गुरु रामानन्दाचार्य पदभाजाः, विद्याभास्करोपाध्यायः, स्वामी वासुदेवाचार्याः। भगवतो बालस्वरूपं योगिनाम् अपि सम्मोहनकरं भवति। येन सम्मोहिताः सर्वे योगिनः ब्रह्मवित्तमाः रससिक्ताः भवन्ति। भगवतो दशरथस्य दिव्यप्राङ्गणे यदा भगवान् जानुभ्यां चलति तदानीं तत्सौन्दर्यं दृष्ट्वा मणिविडम्बिनि तस्य मनोहरे मुदितमग्नमना मुनिमण्डली जपममुञ्चत होमममुञ्चत व्रतममुञ्चत योगममुञ्चत। अयोध्यायां श्रीरामविग्रहस्य प्राणप्रतिष्ठामालक्ष्य सर्वेषु संस्कृतछात्रेषु उत्साहः अस्ति। अयोध्यानगरस्थिते श्रीनिःशुल्कगुरुकुलमहाविद्यालये छात्राः एतस्मिन् अवसरे वेदमन्त्रान् अथ श्रीरामसम्बद्धान् श्लोकान् उच्चारयन्तः सन्ति। प्रिय वीक्षकाः, वार्तावली कार्यक्रमस्य अभिनवाङ्कस्य पुनः प्रसारणम् अद्य प्रातः 7:30 भविष्यति। एतत् पंडित उच्यते। अयोध्या नगरी दिव्या भव्या च या हि वर्तते मर्यादा पुरुषोत्तमस्य भगवतः श्रीरामचन्द्रस्य जन्मभूमिः। श्रीरामः शरणं समस्तजगतां रामं विना का गति। अमोघं दर्शनं राम अमोघस्तव संस्तवः। अमोघास्ते भविष्यन्ति भक्तिमन्तो नरा भुवि। निमन्त्रणमिदं स्वीकुर्वन्तु सर्वैरयोध्यागन्तः। अधुना एतत् वार्ता संस्करणं सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।